अभिवादये अहमस्मि जयेशव व्यासः अत्र भवतां भवतीनां च स्वागतं दूरदर्शन वार्ता प्रसारणे अस्मिन् अथ वार्ताः। केन्द्रीय वित्तमन्त्रिणा अरुण जेटलिना दिल्ली मुख्यमन्त्रिणं समेत्य आम आदमी पार्टी दलस्य कतिपयान् नेतॄन् विरुध्य मानहानेः वादमेकं पञ्जीकारयितुं निर्णीतमस्ति। श्री जेटली केजरीवालं अतिरिच्य कुमार विश्वास आशुतोष संजय सिंह राघव चड्ढा दीपक वाजपेयी इत्येतान् विरुध्य न्यायालयं गमिष्यति। अपमानजनक टिप्पणीं व्याहर्तुं श्री जेटलिना एते समाक्षिप्ताः। प्रधानमंत्री नरेंद्र मोदी गुजरातस्य कच्छस्थले आरक्षी महानिदेशकानां आरक्षी महानिरीक्षकानां च त्रिदिवसीय वार्षिक सम्मेलनस्य समापन समारोहं गतदिने संबोधितवान्। स्वीय संबोधने प्रधानमंत्रिणा प्रतिपादितं यत् आरक्षिभिः सामान्यजनैः सह संवेदनशीलतायाः प्रदर्शनस्य आवश्यकता विद्यते। तेनोदीरितं यत् संस्थानमिदं भूयोपि नवनीयं विधापयितुं शक्यते। प्रधानमंत्री अब्रवीत् यत् आरक्षिबलैः सह स्थानीय समुदायैः सह भद्रतर संबंध स्थापनीयः। अनेनैव सामान्यजनाः आरक्षिभिर्विहितानि कार्याणि सम्मानयिष्यन्ति। प्रधानमंत्री नरेंद्र मोदी लोकसभाध्यक्षायाः सुमित्रा महाजनस्य परिवहन मंत्रिणः नितिन गडकरिणश्च उपस्थितौ सांसदेभ्यः षोडश आसनान् वितं विद्युत चालित आसनद्वयं तत्र लोकसभायै समर्पयिष्यति। परिवहन प्रणाल्यां डीजल तैलस्य समेधमान प्रयोग कारणात् सम्पूर्णेपि देशे नगरेषु वायु प्रदूषण विषयिणी चिन्तानां विद्धे केन्द्र प्रशासनेन पायलट योजनेयं प्रारब्धुं निर्णीतमस्ति। अस्याः योजनायाः अन्तर्गतं राज्यप्रशासनैः डीजल चालितानि अथवा सीएनजी चालितानि 10 बसयानानि विद्युत चालित बसयानत्वेन परिवर्तयिष्यन्ते। संसदी गतिरोध समाप्तेः अनन्तरं शीतकालिक सत्रस्य अन्तिम दिवसत्रये अवरुद्धानि विधायि कार्याणि प्रपूरयिष्यन्ते इति प्रशासनेन आशास्यते। संसदः सदनद्वये विशेषेण राज्यसभायां विगतेषु त्रिषु सप्ताहेषु प्रवर्तमान गतिरोधस्यानन्तरं राज्यसभायाः सभापतिना हामिद अंसारी महोदयेन समाहूते सर्वदलीयो प्रवेशने विधेयकानां अभ्युपगमनं विषये सहमतिर्जाता। सम्प्रति द्रुतवार्ताः। केन्द्रीय वित्त मंत्री अरुण जेटली अब्रवीत यत् तमिलनाडु राज्ये जलौघ पीडितेभ्यः जनेभ्यः सुलभ ऋणं उपायनीकरिष्यते। चेन्नई नगरे मुख्यमंत्रिणा जयललितया सह मेलनानन्तरं श्री जेटलिना उदीरितं यत् राज्ये 28 लक्ष परिवाराः जलौघ पीडिताः सन्ति। दिल्ल्याः निर्भया दुष्कर्म प्रकरणे दोषी किशोरः विमुक्तः। सम्प्रति असौ एकस्य अप्रशासनिक संघटनस्य संरक्षणे स्थास्यति। मुख्य निर्वाचन आयुक्तः नसीम जैदी असम विधानसभा निर्वाचनानां सज्जतां समीक्षितुम् अद्य गुवाहाटी नगरं गमिष्यति। द्विदिवसीय प्रवासावधौ असौ मतदातृ सूच्यां संशोधनं समीक्षिष्यति। मध्यप्रदेशस्य बहुचर्चित व्यापम प्रवञ्चना प्रकरणस्य मुख्य आरोपी पूर्वमंत्री लक्ष्मीकांत शर्मा गतदिने कारागारात् विमुक्तः। इतः प्राक् अन्येषु चतुर्षु प्रकरणेषु उच्चन्यायालयेन तस्मै प्रत्याभूति विमुक्तिः प्रदत्ता। बिहारे शासनाधिकारावाप्तेः अनन्तरं संयुक्त जनता दलेन शरः इति नैर्वाचनिक चिह्नं परिवर्तितुं निर्णीतमस्ति। गतदिने नवदिल्ल्यां दलस्य राष्ट्रिय कार्यकारिण्यः उपवेशने विषयेऽस्मिन् एकः प्रस्तावः सर्वसम्मत्या अभ्युपगतः। बिहारे खगड़िया जनपदे परसहा रेलस्थानकं निकषा दुरापन्नायाः रेल दुर्घटनायाः अनन्तरं मार्गे अस्मिन् रेल यातायातः प्रवर्तितोऽस्ति। गतदिने दुरापन्नायाम् अस्यां दुर्घटनायां काचित् जनधन क्षतिः नैव सञ्जाता। BSNL इति देशस्य बृहत्तम शासकीय दूरसंचार समवायेन प्रीपेड इति प्राक्शुल्कीय सेवायाः नूतन ग्राहकेभ्यः आकारणा शुल्केषु प्रतिशतम् 80% व्यवकलनं विहितमस्ति। श्रीलंका नौसेनाभिर्गतदिने 6 तमिल धीवराः निगृहीताः। एते धीवराः अन्ताराष्ट्रिय जलसीम्नि मत्स्याहरणे निरताः आसन्। चीनस्य सेंझिंग नगरे एकस्मिन् औद्योगिक केन्द्रे सञ्जाते भीषण भूस्खलने गतदिने 22 भवनानि ध्वस्तानि जातानि, अपि च न्यूनातिन्यूनं 22 जनाः विलुप्ताः सूच्यन्ते। स्पेन देशे गतदिने संसदीय निर्वाचनं अनुष्ठितं। मतदानपूर्व सर्वेक्षणानुसारि तत्र राजनीतिक दलानां मध्ये कठोर प्रतिस्पर्धा दृश्यते। वार्ता संस्करणम् एतत् सम्पद्यते। अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।